अथ श्री महादेव स्तुतिः। रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्षणे वरदाय च कृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रणहसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः। विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुं मधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शिरसा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्र्यगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य त्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्षणे वरदाय च कृष्णे पूषणे दशभिदे
देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रन्हसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कीर्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुं मधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शिरसा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्र्यगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य त्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्षणे वरदाय च कृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय
देवदेवाय रनहसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कीर्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुंवी मधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शिरसा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्र्यगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य त्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्षणे वरदाय च कृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रनहसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव
भूतानां पतये नमः। विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कीर्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुं मधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शिरसा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्रियगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे अपरदिने करालाय हर्यक्षणे वरदाय च तृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रणहसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः। विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये
पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुं विमधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शिरसा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्रियगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्षणे वरदाय च कृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रणहसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय
मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुं विमधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शिरसा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्रियगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य त्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे अपरदिने करालाय हर्यक्षणे वरदाय च तृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रन्हसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय
महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुंवीमधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शीर्षा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्र्यगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य त्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे अपरदिने करालाय हर्यक्षणे वरदाय च तृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रन्हसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं
त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुं मधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शीर्षा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्रियगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य त्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्षणे वरदाय च तृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रणहसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कीर्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं
विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुंवी मधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शीर्षा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्रियगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे अपरदिने करालाय हर्यक्षणे वरदाय च तृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रणहसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कीर्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरं ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम्
शितिकण्ठम् अजं शुभ्रं पृथुंवी मधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शिरसा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्रियगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्षणे वरदाय च तृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रणहसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कीर्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुंवी मधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शिरसा देवं
नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्रियगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्षणे वरदाय च तृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रणहसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुं मधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शिरसा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं
सर्वव्यापिनम् ईश्वरं निस्त्रियगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाद्य प्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे अपरदिने करालाय हर्यक्षणे वरदाय च तृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रणहसे उष्णीषिणेषुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरी समीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुं मधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शिरसा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्रियगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं
निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाद्य त्र्ययामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनम् स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनम् भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे अपरदिने करालाय हर्यक्षणे वरदाय च तृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रणहसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुं मधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शीर्षा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्र्यगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं त्र्ययामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाद्य त्र्ययामि शरणं मुहुः यस्य नित्यं विदुः स्थानं
मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे कपर्दिने करालाय हर्यक्षणे वरदाय च कृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रनहसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कृत्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरम् ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुंवी मधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शिरसा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्र्यगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य त्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः
तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं तं प्रपद्ये सनातनं भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम् अदूरस्थममुं देवं प्रकृतेः परतः स्थितं नमामि सर्वलोकस्थं व्रजामि शरणं शिवं रुद्राय शितिकण्ठाय स्वरूपाय सुवर्चसे अपरदिने करालाय हर्यक्षणे वरदाय च कृष्णे पूषणे दशभिदे देवानामधिपाय च क्षेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधायोत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रणहसे उष्णीषिणे सुवक्त्राय पशुहस्ताय पार्षिणे हिरण्यबाहवे राजन्य योग्राय पतये दिशं पशूनां पतये चैव भूतानां पतये नमः विरसाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चानङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणि पतये पृथवे कीर्तिवाससे कपालभूषिणे नित्यं सुवर्णमुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनाय निरसंसाय मृत्यवे बाहुशालिने दण्डिने दद्रप्ततपसे तथैवा क्रूरकर्मिणे सहस्रशिरसे चैव सहस्रचरणाय च विरूपाय स्वरूपाय महारूपाय दंष्टने पिनाकिनं महादेवं महाभोगिनम् अव्ययं त्रिशूलपाणिं वरदं त्र्यम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोसजं त्रिभवं सर्वभूतानां धातारं धरणीधरं ईशानं शङ्करं सर्वं शिवं विश्वेश्वरं भवम् उमापतिं पशुपतिं विश्वरूपं महेश्वरं विरूपाक्षं दशभुजं विश्यद्गङ्गं वृषभध्वजम् उग्रं स्थाणुं शिवं घोरं सर्वं गौरीशमीश्वरम् शितिकण्ठम् अजं शुभ्रं पृथुंवीमधुहरं हरं विश्वरूपं विरूपाक्षं बहुरूपम् उमापतिं प्रणमम्य शिरसा देवं नागाङ्गगदधरं हरं शरण्यं शरणं यामि महादेवं चतुर्मुखं विरोचमानं वपुषा दिव्याभरणभूषितम् अनाद्यन्तमजं शम्भुं सर्वव्यापिनम् ईश्वरं निस्त्र्यगुण्यं निरुद्योगं निर्मलं निधिमोजसां प्रणमम्य प्राञ्जलिः सर्वं प्रयामि शरणं हरं निष्कलं निर्मलं नित्यम् अकारणम् अलेपनम् अध्यात्मवेदमासाध्य त्रयामि शरणं मुहुः यस्य नित्यं विदुः स्थानं मोक्षमध्यान्तं चिन्तकाः योगेशं तत्त्वमार्गस्था कैवल्यपदमक्षरं यं विदुः साङ्गनिर्मुक्ताः सामान्यं समदर्शिनाः तं प्रपद्ये जगद्योनिम् अयोनिं निर्गुणात्मकम् असृजद्यस्तु भूतादीन् सप्तलोकान् सनातनं स्थितः सत्योपरि स्थाणुं
तं प्रपद्ये सनातनं। भक्तानां सुलभं तं तु दुर्लभं दूरपातिनाम्। अदूरस्थममुं देवं प्रकृतेः परतः स्थितं। नमामि सर्वलोकस्थं व्रजामि शरणं शिवम्।